अथैकोनसप्ततितमः सर्गः। कृत्वैव मुदकम् तस्मै प्रस्थितौ राघवौ तदा अवेक्षन्तौ वने सीताम् जग्मतुः पश्चिमाम् दिशम् ताम् दिशम् दक्षिणाम् गत्वा शरचापासिधारिणौ अविप्रहतमैक्ष्वाकौ पन्थानम् प्रतिपेदतुः गुल्मैर्वृक्षैश्च बहुभिर्लताभिश्च प्रवेष्टितम् आवृतम् सर्वतो दुर्गम् गहनम् घोरदर्शनम् व्यतिक्रम्य तु वेगेन गृहीत्वा दक्षिणाम् दिशम् सुभीमम् तन्महारण्यम् व्यतियातौ महाबलौ ततः परम् जनस्थानात् त्रिकोशम् गम्य राघवौ क्रौञ्चारण्यम् विविशतुर्गहनम् तौ महौजसौ नानामेघघनप्रख्यम् प्रहृष्टमिव सर्वतः नानावर्णैः शुभैः पुष्पैर्मृगपक्षिगणैर्युतम् दिदृक्षमाणौ वैदेहीम् तद्वनम् तौ विचिक्यतुः तत्र तत्रावतिष्ठन्तौ सीताहरणदुःखितौ ततः पूर्वेण तौ गत्वा त्रिकोशम् भ्रातरौ तदा क्रौञ्चारण्यमतिक्रम्य मतङ्गाश्रममन्तरे दृष्ट्वा तु तद्वनम् घोरम् बहुभीममृगद्विजम् नानावृक्षसमाकीर्णम् सर्वम् गहनपादपम् ददृशा ते गिरौ तत्र दरीम् दशरथात्मजौ पातालसमगम्भीराम् तमसा नित्यसंवृताम् आसाद्य च नरव्याघ्रौ दर्यास्तस्या विदूरतः ददर्शतुर्महारूपाम् राक्षसीम् विकृताननाम् भयदामल्पसत्त्वानाम् बीभत्साम् रौद्रदर्शनाम् लम्बोदरीम् तीक्ष्णदंष्ट्राम् कराळीम् परुषत्वचम् भक्षयन्तीम् मृगान् भीमान् विकटाम् मुक्तमूर्धजाम् अवैक्षताम् तु तौ तत्र भ्रातरौ रामलक्ष्मणौ सा समासाद्यतौ वीरौ व्रजन्तम् भ्रातुरग्रतः एहिरम् स्यावहेत्युक्त्वा समालम्भत लक्ष्मणम् उवाच चैनम् वचनम् सौमित्रिमुपगुह्य च अहम् त्वयोमुखी नाम लाभस्ते त्वमसि प्रियः नाथ पर्वतदुर्गेषु नदीनाम् पुलिनेषु च आयुश्चिरमिदम् वीरत्वम् मया सह रंस्यसे एवमुक्तस्तु कुपितः खड्गमुद्धृत्य लक्ष्मणः कर्णनासस्तनम् तस्या निचकर्तारि सूदनः कर्णनासे निकृत्ते तु विस्वरम् विननादसा यथा गतम् प्रदुद्राव राक्षसी घोरदर्शना तस्याम् गतायाम् गहनम् व्रजन्तौ वनमोजसा आसेदतुरमित्रघ्नौ भ्रातरौ रामलक्ष्मणौ लक्ष्मणस्तु महातेजाः सत्त्ववान् शीलवान् शुचिः अब्रवीत् प्राञ्जलिर्वाक्यम् भ्रातरम् दीप्ततेजसम् स्पन्दते मे दृढम् बाहुरुद्विग्नमिव मे मनः प्रायशश्चाप्यनिष्टानि निमित्तान्युपलक्षये तस्मात् सज्जीभवार्यत्वम् कुरुष्व वचनम् मम ममैव हि निमित्तानि सद्यः शंसन्ति सम्भ्रमम् एष मञ्जुलको नाम पक्षी परमदारुणः आवयोर्विजयम् युद्धे शंसन्निव विनर्दति तयोरन्वेषतोरेवम् सर्वम् तद्वनमोजसा सञ्जज्ञे विपुलः शब्दः प्रभञ्जन्निव तद्वनम् सम्वेष्टितमिवात्यर्थम् गहनम् मातरिश्वना वनस्य तस्य शब्दोऽभूद्वनमापूरयन्निव तम् शब्दम् काङ्क्षमाणस्तु रामः खड्गी सहानुजः ददर्शसु महाकायम् राक्षसम् विपुलोरसम् आसेदतुश्च तद्रक्षस्तावुभौ प्रमुखे स्थितम् विवृद्धमशिरोग्रीवम् कबन्धमुदरे मुखम् रोमभिर्निशितैस्तीक्ष्णैर्महागिरिमिवोच्छ्रितम् नीलमेघनिभम् रौद्रम् मेघस्तलितनिस्वनम् अग्निज्वालानिकाशेन ललाटस्थेन दीप्यता महापक्षेण पिङ्गेन विपुलेनायतेन च एकेनोरसि घोरेण नयनेन सुदर्शिना महादंष्ट्रोपपन्नन्तम् लेलिहानम् महामुखम् भक्षयन्तम् महाघोरान् रक्षसिंहमृगद्विजान्
घोरौ भुजौ विकुर्वाणमुभौ योजनमायतौ कराभ्याम् विविधान् गृह्य वृक्षान् पक्षिगणान् मृगान् आकर्षन्तम् विकर्षन्तमनेकान् मृगयूथपान् स्थितमावृत्य पन्थानम् तयोर्भ्रात्रोः प्रपन्नयोः अथ तम् समतिक्रम्य क्रोशमात्रम् ददर्शतुः महान्तम् दारुणम् भीमम् कबन्धम् भुजसंवृतम् कबन्धमिव संस्थानादतिघोरप्रदर्शनम् स महाबाहुरत्यर्थम् प्रसार्य विपुलौ भुजौ जग्राहसहितावेव राघवौ पीडयन् बलात् खड्गिनौ दृढधन्वानौ तिग्मतेजौ महाभुजौ भ्रातरौ विवशम् प्राप्तौ कृष्यमाणौ महाबलौ तत्र धैर्याच्च शूरस्तु राघवौ नैव विव्यथे बाल्यादनाश्रयाच्चैव लक्ष्मणस्त्वभिविव्यथे उवाच च विषण्णः सन् राघवम् राघवानुजः पश्य माम् विवशम् वीरराक्षसस्य वशम् गतम् मयैकेन तु निर्युक्तः परिमुच्यस्व राघव माम् हि भूतबलिम् दत्त्वा पलायस्व यथा सुखम् अधिगन्तासि वैदेहीमचिरेणेति मे मतिः प्रतिलभ्य च काकुत्स्थपितृपैतामहीम् महीम् तत्र माम् रामराज्यस्थः स्मर्तुमर्हसि सर्वदा लक्ष्मणेनैव मुक्तस्तु रामः सौमित्रिमब्रवीत् मास्मत्रासंवृथा वीरण हित्वा दृग्विषीदति एतस्मिन्नन्तरे क्रूरो भ्रातरौ रामलक्ष्मणौ तावुवाच महाबाहुः कबन्धो दानवोत्तमः कौयुवाम् वृषभस्कन्धौ महाखड्गधनुर्धरौ घोरम् देशमिमम् प्राप्तौ दैवेन मम चाक्षुषौ वदतम् कार्यमिहवाम् किमर्थम् चागतौ युवा इमम् देशमनुप्राप्तौ क्षुधार्तस्येह तिष्ठतः सबाणचापखड्गौ च तीक्ष्णशृङ्गाविवर्षभौ माम् तूर्णमनुसम्प्राप्तौ दुर्लभम् जीवितम् हि वाम् तस्य तद्वचनम् श्रुत्वा कबन्धस्य दुरात्मनः उवाच लक्ष्मणम् रामो मुखेन परिशुष्यत कृच्छ्रात् कृच्छतरम् प्राप्य दारुणम् सत्यविक्रमा व्यसनम् जीवितान्ताय प्राप्तमप्राप्यताम् प्रिया कालस्य सुमहद्वीर्यम् सर्वभूतेषु लक्ष्मण त्वाम् च माम् च नरव्याघ्रव्यसनैः पश्य मोहितौ न हि भारोऽस्ति दैवस्य सर्वभूतेषु लक्ष्मण शूराश्च बलवन्तश्च कृतास्त्राश्चरणाजिरे कालाभिपन्नाः सीदन्ति यथा वालुकसेतवः इति ब्रुवाणो दृढसत्यविक्रमो महायशादाशरथिः प्रतापवान् अवेक्ष्य सौमित्रिमुदग्रविक्रमस्थिराम् तदा स्वाम् मतिमात्मनाकरोत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 59तमः सर्गः।